अथ 93 सर्गः। सप्रविश्य सभाम् राजा दीनः परमदुःखितः। निशसादासने मुख्ये सिंहः क्रुद्ध इव श्वसन्। अब्रवीच्च सतान् सर्वान् बलमुख्यान् महाबलः। रावणः प्राञ्जलिर्वाक्यम् पुत्रव्यसनकर्षितः। सर्वे भवन्तः सर्वेण हस्त्यश्वेन समावृताः। निर्यान्तु रथसङ्घैश्च पादातैश्चोपशोभिताः। एकम् रामम् परिक्षिप्य समरे हन्तुमर्हथा। वर्षन्तः शरवर्षाणि प्रावृत्काल इवाम्बुदाः। अथवाहम् शरैस्तीक्ष्णैर्भिन्नगात्रम् महाहवे। भवद्भिश्वो निहन्तास्मि रामम् लोकस्य पश्यतः। इत्येतद्वाक्यमादाय राक्षसेन्द्रस्य राक्षसाः। निर्ययुस्ते रथैः शीघ्रैर्नानानीकैश्च संयुताः। परिघान् पट्टिशांश्चैव शरखड्गपरश्वधान्। शरीरान्तकरान् सर्वे चिक्षिपुर्वानरान् प्रति। वानराश्च द्रुमाञ्छैलान् राक्षसान् प्रति चिक्षिपुः। ससङ्ग्रामो महाभीमः सूर्यस्योदयनम् प्रति। रक्षसाम् वानराणाम् च तुमुलः समपद्यत। ते गदाभिश्च चित्राभिः प्रासैः खड्गैः परश्वधैः। अन्योन्यम् समरे जघ्नस्तदा वानरराक्षसाः। एवम् प्रवृत्ते सङ्ग्रामे ह्यद्भुतम् सुमहद्रजः। रक्षसाम् वानराणाम् च शान्तम् शोणितविस्रवैः। मातङ्गरथकूलाश्च शरमत्स्याध्वजद्रुमाः। शरीरसङ्घाटवहाः प्रससृः शोणितापगाः। ततस्ते वानराः सर्वे शोणितौघपरिप्लुताः। ध्वजवर्मरथानश्वान्नानाप्रहरणानि च। आप्लुत्याप्लुत्य समरे वानरेन्द्रा बभञ्जिरे। केशान् कर्णललाटम् च नासिकाश्च प्लवङ्गमाः। रक्षसाम् दशनैस्तीक्ष्णैर्नखैश्चापि व्यकर्तयन्। एकैकम् राक्षसम् सङ्ख्ये 100 वानरपुङ्गवाः। अभ्यधावन्त फलिनम् वृक्षम् शकुनयो यथा। तदा गदाभिर्गुर्वीभिः प्रासैः खड्गैः परश्वधैः। निर्जघ्नुर्वानरान् घोरान् राक्षसाः पर्वतोपमाः। राक्षसैर्वध्यमानानाम् वानराणाम् महाचमूः। शरण्यम् शरणम् याता रामम् दशरथात्मजम्। ततो रामो महातेजा धनुरादाय वीर्यवान्। प्रविश्य राक्षसम् सैन्यम् शरवर्षम् ववर्ष च। प्रविष्टम् तु तदा रामम् मेघाः सूर्यमिवाम्बरे। नाधिजग्मुर्महाघोरा निर्दहन्तम् शराग्निना। कृतान्येव सुघोराणि रामेण रजनीचराः। रणे रामस्य ददृशः कर्माण्यसुकराणि ते। चालयन्तम् महासैन्यम् विधमन्तम् महारथान्। ददृशुस्तेन वैरामम् वातम् वनगतम् यथा। छिन्नम् भिन्नम् शरैर्दग्धम् प्रभग्नम् शस्त्रपीडितम्। बलम् रामेण ददृशुर्नरामम् शीघ्रकारिणम्। प्रहरन्तम् शरीरेषु न ते पश्यन्ति राघवम्। इन्द्रियार्थेषु तिष्ठन्तम् भूतात्मानमिव प्रजाः। एष हन्ति गजानीकमेष हन्ति महारथान्। एष हन्ति शरैस्तीक्ष्णैः पदातीन् वाजिभिः सह। इति ते राक्षसाः सर्वे रामस्य सदृशान् रणे। अन्योन्यम् कुपिता जघ्नुः सादृश्याद्राघवस्य तु। न ते ददृशिरे रामम् दहन्तमपि वाहिनीम्। मोहिताः परमास्त्रेण गान्धर्वेण महात्मना। ते तु रामसहस्राणि रणे पश्यन्ति राक्षसाः। पुनः पश्यन्ति काकुत्स्थमेकमेव महाहवे। भ्रमन्तीम् काञ्चनीम् कोटिम् कार्मुकस्य महात्मनः। अलातचक्रप्रतिमाम् ददृशुस्तेन राघवम्। शरीरनाभिसत्त्वार्चिः शरारम् नेमिकार्मुकम्। ज्याघोषतलनिर्घोषम् तेजो बुद्धिगुणप्रभम्। दिव्यास्त्रगुणपर्यन्तम् निघ्नन्तम् युधि राक्षसान्। ददृशो रामचक्रम् तत्कालचक्रमिव प्रजाः।
अनीकम् 10,000 रथानाम् वातरंहसाम् 18,000 कुञ्जराणाम् तरस्विनाम् 14,000 सारोहाणाम् च वाजिनाम् पूर्णे 100,000 राक्षसानाम् पदातिनाम् दिवसस्याष्टभागेन शरैरग्निशिखोपमैः हतान्येकेन रामेण रक्षसाम् कामरूपिणा ते हताश्वाहतरथाः शान्ता विमथितध्वजाः अभिपेतुः पुरीम् लङ्काम् हतशेषा निशाचराः हतैर्गजपदात्यश्वैस्तद्बभूवरणाजिरम् आक्रीडभूमिः क्रुद्धस्य रुद्रस्येव महात्मनः ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः साधु साध्विति रामस्य तत्कर्म समपूजयन् अब्रवीच्च तदा रामः सुग्रीवम् प्रत्यनन्तरम् विभीषणम् च धर्मात्मा हनूमन्तम् च वानरम् जाम्बवन्तम् हरिश्रेष्ठम् मैन्दद्विविधमेव च एतदस्त्रबलम् दिव्यम् मम वा त्र्यम्बकस्य वा निहत्यताम् राक्षसराजवाहिनीम् रामस्तदा शक्रसमो महात्मा अस्त्रेषु शस्त्रेषु जितक्लमश्च संस्तूयते देवगणैः प्रहृष्टैः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 93तमः सर्गः।